सिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूर्यं जयं जयम् उत्पन्नं जयम् ॐ
सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं
सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं
जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उद्दीपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं
जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं ध्रुवम् जयं सूयं जयं जयम् उत्तिपन्नं जयम् ऊपं ह्रियं श्रियम्
जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्तिपन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं
ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं ध्रुवं जयं सूयं
जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं दुःखं जयं सूयं जयं जयम्